शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। श्री गणेश अष्टोत्तरशतनामावलिः प्रारम्भः। ॐ गजाननाय नमः। ॐ गणाध्यक्षाय नमः। ॐ विघ्नराजाय नमः। ॐ विनायकाय नमः। ॐ द्वैमातुराय नमः। ॐ द्विमुखाय नमः। ॐ प्रमुखाय नमः। ॐ सुमुखाय नमः। ॐ कृतिने नमः। ॐ सुप्रदीपाय नमः। ॐ सुखनिधये नमः। ॐ सुराध्यक्षाय नमः। ॐ सुरारिघ्नाय नमः। ॐ महागणपतये नमः। ॐ मान्याय नमः। ॐ महाकालाय नमः। ॐ महाबलाय नमः। ॐ हेरम्बाय नमः। ॐ लम्बजठराय नमः। ॐ ह्रस्वग्रीवाय नमः। ॐ महोदराय नमः। ॐ मदोत्कटाय नमः। ॐ महावीराय नमः। ॐ मन्त्रिणे नमः। ॐ मङ्गलस्वराय नमः। ॐ प्रमदाय नमः। ॐ प्रथमाय नमः। ॐ प्राज्ञाय नमः। ॐ विघ्नकर्त्रे नमः। ॐ विघ्नहन्त्रे नमः। ॐ विश्वनेत्रे नमः। ॐ विराट्पतये नमः। ॐ श्रीपतये नमः। ॐ वाक्पतये नमः। ॐ शृङ्गारिणे नमः। ॐ आश्रितवत्सलाय नमः। ॐ शिवप्रियाय नमः। ॐ शीघ्रकारिणे नमः। ॐ शाश्वताय नमः। ॐ बलाय नमः। ॐ बलोत्थिताय नमः। ॐ भवात्मजाय नमः। ॐ पुराणपुरुषाय नमः। ॐ पूष्णे नमः। ॐ पुष्करोक्षिप्तवारिणे नमः। ॐ अग्रगण्याय नमः। ॐ अग्रपूज्याय नमः। ॐ अग्रगामिने नमः। ॐ मन्त्रकृते नमः। ॐ चामीकरप्रभाय नमः। ॐ सर्वाय नमः। ॐ सर्वोपास्याय नमः। ॐ सर्वकर्त्रे नमः। ॐ सर्वनेत्रे नमः। ॐ सर्वसिद्धिप्रदाय नमः। ॐ सर्वसिद्धये नमः। ॐ पञ्चहस्ताय नमः। ॐ पार्वतीनन्दनाय नमः। ॐ प्रभवे नमः। ॐ कुमारगुरवे नमः। ॐ अक्षोभ्याय नमः। ॐ कुञ्जरासुरभञ्जनाय नमः। ॐ प्रमोदाय नमः। ॐ मोदकप्रियाय नमः। ॐ कान्तिमते नमः। ॐ धृतिमते नमः। ॐ कामिने नमः। ॐ कपित्थवनप्रियाय नमः। ॐ ब्रह्मचारिणे नमः। ॐ ब्रह्मरूपिणे नमः। ॐ ब्रह्मविद्यादिदानभुवे नमः। ॐ जिष्णवे नमः। ॐ विष्णुप्रियाय नमः। ॐ भक्तजीविताय नमः। ॐ जितमन्मथाय नमः। ॐ ऐश्वर्यकारणाय नमः। ॐ यूयसे नमः। ॐ यक्षकिन्नरसेविताय नमः। ॐ गङ्गासुताय नमः। ॐ गणाधीशाय नमः। ॐ गम्भीरनिनदाय नमः। ॐ वटवे नमः। ॐ अभीष्टवरदायिने नमः। ॐ ज्योतिषे नमः। ॐ भक्तनिधये नमः। ॐ भावगम्याय नमः। ॐ मङ्गलप्रदाय नमः। ॐ अव्यक्ताय नमः। ॐ अप्राकृतपराक्रमाय नमः। ॐ सत्यधर्मिणे नमः। ॐ सखये नमः। ॐ सरसाम्बुनिधये नमः। ॐ महेशाय नमः। ॐ दिव्याङ्गाय नमः। ॐ मणिकिङ्किणिमेखलाय नमः। ॐ समस्तदेवतामूर्तये नमः। ॐ सहिष्णवे नमः। ॐ सततोत्थिताय नमः। ॐ विघातकारिणे नमः। ॐ विश्वदृशे नमः। ॐ विश्वरक्षाकृते नमः। ॐ कल्याणगुरवे नमः। ॐ उन्मत्तवेषाय नमः। ॐ अपराजिते नमः। ॐ समस्तजगदाधाराय नमः। ॐ सर्वैश्वर्यप्रदाय नमः। ॐ आक्रान्तचिरचित्प्रभवे नमः। ॐ श्रीविघ्नेश्वराय नमः। इति श्री गणेश अष्टोत्तरशतनामावली सम्पूर्णम्।